बोधशतकम् विद्यार्थिगुणाः। ज्ञानतृष्णा गुरौ निष्ठा सदाध्ययनदक्षता एकाग्रता महत्त्वेच्छा विद्यार्थिगुणपञ्चकम्। संथा ज्ञानतृष्णा गुरौ निष्ठा ज्ञानतृष्णा गुरौ निष्ठा सदाध्ययनदक्षता सदाध्ययनदक्षता एकाग्रता महत्त्वेच्छा एकाग्रता महत्त्वेच्छा विद्यार्थिगुणपञ्चकम्। विद्यार्थिगुणपञ्चकम्। ज्ञानतृष्णा गुरौ निष्ठा सदाध्ययनदक्षता एकाग्रता महत्त्वेच्छा विद्यार्थिगुणपञ्चकम्। सुखार्थी चेत्यजेत् विद्यां विद्यार्थी चेत्यजेत् सुखम्। सुखार्थिनः कुतो विद्या कुतो विद्यार्थिनः सुखम्। संथा सुखार्थी चेत्यजेत् विद्यां सुखार्थी चेत्यजेत् विद्यां विद्यार्थी चेत्यजेत् सुखम्। विद्यार्थी चेत्यजेत् सुखम्। सुखार्थिनः कुतो विद्या सुखार्थिनः कुतो विद्या कुतो विद्यार्थिनः सुखम्। कुतो विद्यार्थिनः सुखम्। सुखार्थी चेत्यजेत् विद्यां विद्यार्थी चेत्यजेत् सुखम्। सुखार्थिनः कुतो विद्या कुतो विद्यार्थिनः सुखम्। अलसस्य कुतो विद्या अविद्यस्य कुतो धनम्। अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम्। संथा अलसस्य कुतो विद्या अलसस्य कुतो विद्या अविद्यस्य कुतो धनम्। अविद्यस्य कुतो धनम्। अधनस्य कुतो मित्रम् अधनस्य कुतो मित्रम् अमित्रस्य कुतः सुखम्। अमित्रस्य कुतः सुखम्। अनालस्यं ब्रह्मचर्यं शीलं गुरुजनादरः स्वावलम्बो दृढाभ्यासः षडेते छात्रसद्गुणाः। संथा अनालस्यं ब्रह्मचर्यं अनालस्यं ब्रह्मचर्यं शीलं गुरुजनादरः शीलं गुरुजनादरः स्वावलम्बो दृढाभ्यासः स्वावलम्बो दृढाभ्यासः षडेते छात्रसद्गुणाः। षडेते छात्रसद्गुणाः।